हिरण्यगर्भयित्येतः येन द्योरुग्रा पृथिवी च दृढायेन स्वस्तभितञ्येन नाकाः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा आविधेम यं क्रन्दसि अवसादस्तभामे अभ्रीक्षेताम् मनसा रेजमाने यत्राभिसूरपुदीतो विभाति कस्मै देवाय हविषा आविधेम आपो हयद्भृहतीर्विश्वमायम् गर्भम् दधानाजनयन्तीरग्निम् ततो देवानाग्ने समवत्तता सुरेकः कस्मै देवाय हविषा आविधेम यस्त्विवापो महिमा पर्यपश्यद्दक्षम् दधानाजनयन्तीर्यज्ञम् यो देवेष्वधि देवये कासीयत्तस्मै देवाय हविषा आविधेम मानो हिग्रसीयज्जनिताय प्रे सूर्यायो वादिवज्ञ सत्यधम् वाजान यश्चावश्चन्द्रा बृहति यद्वजानकस्मै देवाय हविषा आविधेम प्रजापते तत्पदेतान्यो विश्वा जातानि परिताबभूव यत्कामास्ते जुहुमस्तन्न अस्तु भजज्ञस्यामपतयोरयीणाम् अग्न आयोग्यशिपवसासुवोर्चमिषञ्चनः आरे बाधस्वदुच्छृणाम् अग्ने पवस्व स्वपाः अस्मे वत्सस्व वीर्यम् तद्भद्रयिम् मयि कोशम् अग्निर्विषिपवमानत्वाञ्च यम्यः पुरोहीतः तमीमहे महागयम् अभित्वा सूरणो नुमो दुग्धायिव धेनवाः ईशा नमस्य जगदस्वद्विषमीशा नमिन्द्रतस्थुषाः न त्वामाम् अन्यो दिव्यो न पार्थिवो न जातो न जनिष्यते अश्वायन्तो मघवन्यन्द्रवाजिनो गव्यन्तस्त्वाहवामहे त्वामिद्धि हवामहे सातो वाजस्य कारवाः त्वाम् वृत्रेऽस्मिन् रसत्पतिम् नरस्त्वाम् काष्ठाः सर्वतः सत्पन्नस्तिक्रमज्रहस्तधिष्णुयामहस्तमानो अद्रिवः गावस्वग्रथ्यामिन्द्रसङ्गीरसत्रावाजन्नजिज्ञुषे कया नश्चित्र आभूवदूती सदा वृधः सखा कया सतिष्ठया वृता कस्त्वा सत्यो मदा नाम् मग्नेष्ठो मत्सदन्धसः गृहाति दारुजेवसु अभीषणः सखी नाम पिता चरित्रेणाम् सतम्भवास्यूतये यज्ञायिज्ञावो अग्नये गिरा गिरा च दक्षसे प्रवयममृतम् जातवेदसम् प्रियम् मित्रम् न सज्ञे शिशम् ओज्जो न पातज्ञे सहितायमस्मयुद्दासे एव हव्यदातये भुवत्पादे अश्वपिता भुवद्भृत उतत्राता तनूनाम् संवत्सरोऽसि परिवत्सरोऽसीरावत्सरोऽसि वत्सरोऽसि वत्सरोऽसि उषसस्ते कल्पन्तामहोरात्रास्ते कल्पन्तामघ्रमासास्ते कल्पन्ताम् मासास्ते कल्पन्तामावस्ते कल्पन्ताग्नेसंवत्सरस्ते कल्पताम् प्रेत्याये सञ्चाञ्च प्रचसारया सुपर्णचिदासितया देवतयाङ्गिरस्वध्रुवस्यीला ॐ इति एकोनत्रिंशोऽध्यायः
अथ त्रिंशोऽध्यायः ॐ होता आयक्षत समिधेन्द्र मिलस्पदे नाभा पृथिव्या अधि दिवो वष्मन् समिध्य तवो जिष्ठश्च ऋणे सहां वेत्वाज्यस्य होतर्विग होता आयक्षत्तनूनपातमोदिहृज्येतारवपरादितम् इन्द्रम् देवज्ञः सर्विदम् पतिभिर्मधुमत्तमय्यन्नरासज्ञसे न तेजसा वेत्वाज्यस्य होतर्यजा होता यक्षतिराभिरिन्द्रामीरितमाजुह्वा नमवत्यम् देवो देवैस्तवीर्यो वज्राहस्तपुरन्दरो वेत्वाज्यस्य होतर्यजा होता यक्षद्वर्हिषीन्द्रम् निषद्वदम् रेषभन्नर्यापसम् वसुभिरुद्रैरादित्यैस्तयुद्भिर्बर्हिरासदद्वेत्वाज्यस्य होतर्यजा होता आयक्षदो जो न वीर्यज्ञसहोद्वारयिन्द्रामवर्धयन् सुप्रायणा अस्मिन् यज्ञे विश्रायन्तावृतावृधोद्वारयिन्द्राय मेघुषेऽव्यन्त्वाज्यस्य होतर्यजा होता आयक्षदुषे इन्द्रस्य धेनो सुलुभे मातरा मही सवातरौ न तेजसा वत्समिन्द्रमवद्धताम् भीतामाज्यस्य होतर्यजा होता आयक्षद्वेयम् व्याहोता आनाभिषजा सखा आया हविषेन्द्रम् विषज्यतः कवीदेवौ प्रचेतसायुञ्जाय दत्त इन्द्रियम् वीतामाज्यस्य होतर्यजा होता आयक्षद्विश्रो देवीयन्नभेषजन्त्रयस्त्रिधाता गोपसयिला सरस्वती भारती महीः इन्द्रावत्नेर्हविष्मातीर्यन्त्वाज्यस्य होतर्यजा होता आयक्षत्तष्टारमिन्द्रम् देवम् विषयज्ञे सुयजम् घृतश्रियम् पुरुरूपज्ञे सुरेतासम् मघोरमिन्द्रायत्तष्टादलिन्द्रियाणि वेत्वाज्यस्य होतर्यजा होता आयक्षद्वनस्पतिज्ञे समितारज्ञे शतक्रातुम् धियो जोष्टारमिन्द्रियम् मध्वा आसमन्द्यम् पतिभिः सुरेभिः स्वदापि यज्ञम् मधुगाघृतेन वेत्वाज्यस्य होतर्यजा होता आयक्षदिन्द्रज्ञस्वाहाज्यस्य स्वाहा मेदशस्वाहा स्तोकानाग्रस्वाहा स्वाहाकृतीनाग्रस्वाहा हव्यसोक्तीनाम् स्वाहा देवाहाज्यवायुषाणा इन्द्राज्यस्य व्यन्तु होतर्यजा देवम् बलिरिन्द्रज्ञेषु देवम् देवैर्वीरवस्तीयन्नम् वेद्यामवर्धयत् वस्तो अर्भृतम् प्राप्तोऽद्भृतज्ञे राजा बलिष्मतोऽत्यागाद्वसुवने वसुधेयस्य वेतु यजा देवीयद्वारयिन्द्रज्ञे सम्भ्राते वीरग्र्यामन्दवर्धयन् आवत्सेन तरुणेन कुमारेण च वीवदावार्वाणज्ञे रेणुकाकारम् नुदन्ताम् वसुवने वसुधेयस्य व्यम् त्रियजा देवी उषासानक्तेन्द्रै यज्ञे प्रायत्यह्वेताम् दैवीयर्विसप्रायाशिष्टाग्ने सुप्रीते सुधीते वसुवने वसुधेयस्य गीताञ्जजा देवी योष्ट्रीवसुधिति देवमिन्द्रमवद्धता अयाम्यन्याघाद्वेषाग्रस्याम्यावक्षद्वसुवार्या निजचापानाय शिक्षिते वासुवने वसुदेकस्तवीताञ्च च देवी पूर्वजाहूति दुघे सुदुघे पयसेन्द्रमवर्धताम्
jagatīyam chandāyam driyamānatvā haṅgāṁ vajodadadvītāmājyasya hotarjaja hota āyakṣabhe sasvatīrstisro devīyam hīraṇyayīyam bhārātīyam prihatīyam mahīyam patimindram vajodasam virājan chandāyam driyam dhemaṅgāṁ navajodadadhyam vājyasya hotarjaja होता यक्षत्सुरेता संतष्टाहारं पुष्टिवर्धानज्ञे रूपाणि विभ्रातं पृथक् पुष्टिमिन्द्रं वयोधसं द्विपदं चन्दायिन्द्रियमुक्षाणङ्गां नवयोदधत्ते त्वाज्यस्य होतर्यज होता यक्षध्वनस्पतिज्ञे समितारज्ञे शतक्रातज्ञे हिरण्यवन्नमुक्तिनज्ञे रसमाभिभ्रातं वसिंहगमिन्द्रं वयोधसम् रघुवं चन्दायिं प्रियं वसां देहकङ्गां वयोदधत्ते त्वाज्यस्य होतर्यज होता यक्षस्वाहाकृतिरग्निं गृहपातिं पृथग्वरुणं भेषजं कविं क्षत्रमिन्द्रं वयोधसम् अतिच्छन्दसं छन्दायिं प्रियं मृगदेशभङ्गां वयोदधद्यं त्वाज्यस्य होतर्यज देवं बलिर्वायोधसं देवमिन्द्रामवर्धयते गायत्र्याच्छन्दसेन्द्रियं चक्षुरिन्द्रे वयोदधद्वसुवने वसुधेयस्य वेतुयजा देवी अद्वारो वयोधसर्गे शुचिमिन्द्रामवर्धयन् उष्णिहाच्छन्दसेन्द्रियं प्राणमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वियन्तु यजा देवी उषासानक्ताः देवमिन्द्रं वयोधसं देवी देवमावर्धता अनुष्टुभाच्छन्दसेन्द्रियं बलमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वीताय च देवी योष्ट्रीवसुधिति देवमिन्द्रं वयोधसं देवी देवमावर्धता बृहत्याच्छन्दसेन्द्रियग्रश्रोत्रमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वीताय्यज देवी भूवर्जाहूती दुघे सुजुघे पयसेन्द्रं वयोदसं देवी देवमावर्धता पङ्क्त्याच्छन्दसेन्द्रियज्ञे शुक्रमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वीताय्यज देवादीं व्याहोदादा देवमिन्द्रं वयोधसं देवौ देवमावर्धताम् पृष्टुभाच्छन्दसेन्द्रियं त्रिषिमिन्द्रे वयोदधद्वसुवने वसुदेवस्य वीतायज देवी अस्तिस्वस्तिश्रो देवी अर्वयोधसं प्रतिमिन्द्रमवर्धयन् जगत्याच्छन्दसेन्द्रियज्ञोषमिन्द्रे वयोदधद्वसुवने वसुदेवस्यव्यं तु यजा देवो नरासज्ञेशो देवमिन्द्रं वयोधसं देवो देवमावर्धयत् दिवाच्छन्दसेन्द्रियं रूपमिन्द्रे वयोदधद्वसुवने वसुदेवस्तवेतु यजा देवो वनस्पतिर्देवमिन्द्रं वयोधसं देवो देवमावर्धयत् पिबराच्छन्दसेन्द्रियं भगमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वेतुयज देवं बलिर्वारीतीनां देवमिन्द्रं वयोधसं देवं देवमावर्धयत् कतुभाच्छन्दसेन्द्रियं यशयं देवयोदधद्वसुवने वसुधेयस्य वेतुयज देवो अग्निश्रेष्टकद्देवमिन्द्रं वयोदसं देवो देवमावर्धयत् अतिच्छन्दसाच्छन्दसेन्द्रियं क्षत्रमिन्द्रे वयोदधद्वसुवने वसुधेयस्य वेतुयज अग्निमद्यहोदारमवृणीतानि यजमानः पचन् भक्तिः पचन् पुरोलासं बध्नन्निन्द्राय वयोधसेच्छागम् सोपस्था अद्य देवो वनस्पतिरभवन्द्राय वयोधसेच्छागेन
अघत्तम् मे रक्त प्रतिपचताभिर्भेदवी मृधत पुरोणाशेन त्वामद्यर्षे ॐ इति त्रिंशोऽध्यायः। अथ एकत्रिंशोऽध्यायः। ॐ समिद्धो अञ्जन् कृतरं मतीनां घृतमग्ने मधुमत्पिन्दमानः वाजीवहन् वाजिनं जातवेदो देवानां मक्षिप्रियमासतस्थम् घृतेनाञ्जन् सम्पथो देवजानां प्रजानं वाज्यव्ये तु देवान् अनत्वा सप्ते प्रदिशश्च चन्ताग्रस्तधामस्मै यजमानाय धेहि ईयज्ञस्यासि वन्द्यश्च वाजिन्नासुश्चासि मेऽभ्यश्च सप्ते अग्निष्ट्वा देवैर्वसोभिः सजोषाः प्रीतं वह्निं वहतु जातवेदाः स्थीरम् बर्हिः सृष्टरी माजुषानोलु पृथुप्रथमानम् पृथिव्याम् देवेभिर्युक्तमदीतिः सजोषास्योनम् गृह्वानासो विते दधातु एतावूवः सुभगा विश्वलोपाविपक्षोऽभिश्रयमाणावृदातैः विश्वाः सतीः कवशः सुम्भमानाद्वारो देवीः सुप्रायणा भवन्तु अन्तरा मित्रावरो नाचरन्ति मुखम् यज्ञानामभिसंविदाने उषासा वाग्येषु हिरण्येषु शिल्पे ऋतस्य योना इह सादयामि प्रथमा वाग्येषरथिना सुवर्णा देवो पश्यन्तौ भुवनानि विश्वा अभिप्रयम् चोदना वाम्यमाना होता राज्योतिप्रदिशा दिशन्ता आदित्ययन्नो भारती वष्टुयज्ञज्ञे सरस्वती सह रुद्रेयन्न आवीत् इडोपाहूता वसुभिः सजोषा यज्ञम् नो देवीरमृतेषु धत्ता त्वष्टा वीरम् देवका मञ्जजानत्वष्टुरर्वा जायत आशुरस्वाः त्वष्टेदम् विश्वम् भुवानञ्जजानभो कर्तारमिह यक्षिहोतः अश्वाभृतेरत्मन्यासमत्तमुपादेवा वेतु सप्राथयेतु मनस्पतिर्देवलोकम् प्रजानम् नग्निना हव्यास्वादितानि वक्षत् प्रजापतेऽस्तपसा वावृधानः सद्यो जातो दधिषे यज्ञमग्ने साहा कृतेन हविषा पुरोगाया हि साध्या हविरदन्तु देवाः केतुम् गृह्णन्न केतवेपेशो मल्या अपेशसे समुषद्भिरजा यथाः जीवो तस्यैव भवति प्रतीकम् यद्वन्मीयापि समदामुपस्थे अनाविद्यया तन्वादयत्वज्ञे हृत्वा ब्रह्मा नो महिमापि वक्तु ध्रन्वा नागाधन्वा नाजिञ्जये मदन्वा नादीयौराः समदो जयेम धनुःसत्वारपकामम् क्रीणोति धन्वा नासन्वा प्रदिशो जयेम ते आचरन्ति समाने वयोषा भाते वा पुत्रम् विभृतामुपस्थे अपशत्रोऽहम् विध्यताज्ञसंविधाने आत्मी इमे विष्फुरन्ति अमित्रान् वक्षन्ति वेदागानीगन्ति कर्णम् प्रियज्ञे सखायम् परिशस्त जाना योषे वसिन्ते वितताभिधम् भञ्जायज्ञे समाने पारयन्ति अहीरिव भोगयपर्येति बाहुञ्जाया हेतिम् परिबाधमानः
तस्तग्नो विश्वा वजुनानि विद्वान् पुमान् पुमाग्ने सम्परे पातु विश्वताः बह्वीदाम् पिता बहुरश्च पुत्रश्चिश्चापेणोति समानामगत्या इषुधिः सङ्कापृतानाश्च सर्वाः पृष्ठे निनभ्रोजयति प्रसूतः सुवर्णम् वस्ते मृगो अस्यादन्तोगोभिः सन्नद्धा पतति प्रसूता यत्रा नरः सन्तविषद्रवम् पितत्रास्मभ्यमिषावश्शर्मा यज्ञेशन् वनस्पते वीयड्वम् गोहि भूया अस्मत्साखा प्रतराणस्वीराः गोभिः सम्मद्धो असि वीडयश्वास्थापाते जयतु जेत्वानि रथे तिष्ठन् दयति वाचिलः पुरो यत्र यत्र कामयते सुषारथिः अभीषूताम् महिमानम् प्रणायतमनः पश्चादनो यच्छन्ति रश्मयाः आयङ्क्षन्तिषाम् वेषाम् जघना उपाजिघ्नते अश्वाजनिप्रचेतसोऽश्वाम् समत्सूचोदय उपश्वासय पृथिवीमुतद्याम् को वृत्राते मनुताम् विष्टीतम् जगत् सदन्दुभे सजोरिन्द्रेण देवैरद्धूराद्रवीयो अपासेधशत्रून् यदक्रन्दप्रथमम् जायमानभुज्यम् स मुद्रादुतभापुरीषात् शेलस्य पक्षाहरिणस्य बाहूपस्तुत्यम् मयि जातम् ते अर्वन् यमेन दत्तम् कृतयेन मायुनगिन्द्रायेण प्रथमो अध्यतिष्ठत् गन्धर्वो अस्य रशनामायुघ्नाप्सु राजश्वम् वसवो निरकष्टा असीयमो अस्यादित्यो अर्वन्नसि कृतो गुह्येनम् रतेन असि सोमेन समया विवृत्त आहुस्ते अत्रीणि दिविबन्धनानि त्रीणीत आहृद्दिविबन्धनानि त्रीम् यत्सुत्रीम् यम् तस्य भद्रे उतेव मेवरुणच्छन् सर्वण्यत्रा आत आहुक्वारमम् च नित्रम् इमा देवायन्नवमार्जनानीमा सफानाज्ञसयतम् निधानाः अत्रा ते भद्रालशनापस्य मृतस्य याभिरक्षन्ति गोपाः आत्मानम् ते मनसाराधजानामवो दिवापतयम् तम् पतङ्गम् शिरो अपश्यम् पतिभिस्तुगे वीरणेन भज्येहवानम् पकत्री अत्रा ते रूपमुत्तममापश्यम् जिगीषमानविष आपदेवोः यदा ते मर्तो अनुभो गमानलादिव्यधिष्ठमोषधीरजीगः अनुद्वारथो अनुमल्यो अर्वन्ननुगावो नुभगः कणीनाम् अनुव्राता सस्तव सख्यमीयुरनु देवा बाबिले वीर्जम् ते हिरण्यशृङ्गोयो अस्य बादामनोजवारयन्द्रा आसीत् देवायुधस्य विरज्ञमायन्यो अर्वन्तम् प्रथमो अध्यतिष्ठत् ीयर्मान्तासस्यैकमध्यमासः सग्ने सूराणासो दिव्यासो हत्या आह अग्ने सायैव श्रेणिशो यातम् ते यदाक्षीषु दिव्यमध्यमश्वाः तव शरीरम् पतयिष्वन्तव चित्तम् वातायि वध्रजीवान् तव शृङ्गा निविष्ठीता पुरुत्रारण्येषु च भूराणाचरन्ति उपप्रागाच्छसानम् वाभ्यम् वा देवद्री चामनसा दीर्ध्यानः अजः पुरोणीयतेनाभीरस्यानुपश्चात्कमयो यन्ति देभाः उपप्रागात्परमै यत्सदस्तमर्वाम् अच्छा पितरम् मातरम् च
अद्यादेवाञ्जुष्टातमो हि गम्या अथा सा अस्ते दाशुषेवाद्यानि समिद्धो अद्यमनुषो द्रोणे देवो देवान्यजसि जातवेदः आचवः विक्रमहस्ति कित्वाम् पन्दूतः कविरासि प्रचेताः तनोनपात्प्रसरितस्य जानाम् मद्वा समन्तम् स्वादया शुचिह्वा मन्वान्निधिभिरुतयज्ञवृन्दम् देवत्रा च कृणप्यध्वरन्नाः न दासज्ञसमहिमानामेषामुपस्तोषामयजतस्याजग्नीः ये शुक्रदावत्सु च योगिजन्धास्वन्ति देवा उपजानिहंजा आचरित्वा आनयीर्ज्योवन्द्यश्चायाश्चग्ने वसुभिः सजोषाः त्वम् देवानामसि यः पहोतासयेनान्यक्षीषितो यजीयान् प्राचीनम् बर्हि प्रतिशा पृथिव्यावस्तोरस्यावृज्यते अग्रे अह्मा यः प्रसते वितरम् वरीयो देवेभ्यो अदीतये स्योनम् वचस्पतेवम् यया विश्रायम् ताम् पतिभ्यो न जनाय शुम्भमानाः देवी अद्वारो बृहतेऽविश्वमिन्द्रा देवेभ्यो भवदसुप्रायणाः आश्वयन्ति यजते उपाके उषा सादक्ता सततान् नियो नौ दिव्ये योषाणे बृहति सुरुक्मे अधिश्रियज्ञे शुक्रविशम् दधाने ्याहोतारा प्रथमा सुवाचाभिमानायज्ञम् मनोषो यजद्धि प्रचोदयम् तादिकथेषु कारो प्राचीनम् ज्योतिप्रदिशादिसन्ता आनो यज्ञम् भारतीतूय मेऽप्युलामनुष्वदिह चेतजम् तिस्रो देवेऽब्रवीरेरज्ञस्यो रज्ञसरस्वती स्ववासः सदन्तु यैवेऽद्या वा पृथिवीजयित्रीरूपैरपि ज्ञशब्दुवानानि विश्वाः तमद्यहोतरिषितो यजीयान् देवम् कष्टारमिगयक्षिविद्वान् उपावासि चत्मन्यासमन्यम् देवानाम् वाचारुधाहवीग्नेषि वनस्पतिः समिता देव अग्निस्वदम् तु हव्यम् मधुना धृतेन सद्यो जातो अव्याविमीतयज्ञमग्निर्देवानामभवत् पुरोगाः अस्य होतप्रतिश्रुतस्य वाचि स्वाहा आकृतज्ञहविरादन्तु देवाः अग्नये गायत्राय त्रिवृते राथम् बलायाष्टाकापालयिन्द्राय त्रयष्टोभाय पञ्चदशाय पार्हतालीकादशकमालो विश्वेभ्यो देवेभ्यो जागातेभ्यः सप्तदशेभ्यो वैरूपेभ्यो द्वादशकपालो मित्रावरुणाभ्यामानुष्टुवाभ्यामेकविघ्नेशाभ्याम् वै राजाभ्याम् त्वयस्या बृहस्पता ये पाङ्काय तृणवाय शाक्वराय चरुस्सावित्र औष्णीहाय त्रयस्त्रिग्नेशाय रैवताय द्वादशकपालप्राजापत्यश्चरुरदित्यै विष्णोपत्न्यै चरुरग्नये वैश्वानराय द्वादशकपालो नो मत्या अष्टाकपालः ज्ञेयः कृष्णग्रीवस्तारस्वती मेषी बभ्रुः सौन्द्रः पौष्णस्यामस्येति पृष्ठो वार्हस्पत्यः शिल्पो वैश्वदेवः ऐन्द्रोमादृतः कल्माष ऐन्द्राग्नः सज्ञहीतोरामः सावित्रो वा आरुणः कृष्ण एकाशिति पात्रे त्वाः अग्नयेनी कवते रोहिताञ्जिरनद्वानधोरा आमौ सावित्रौ पौरष्णौ रजतनाभीवैश्वदेवौ विषङ्गौ तु वरौ
मारुतः कल्माष आग्नेय कृष्णोजस्रारस्वती मे शिवा आरुणः पे स्वाहा ॐ इति एकत्रिंशोऽध्यायः अथ द्वात्रिंशोऽध्यायः ॐ अस्याजरा आसो दमा मरित्रा अत्रद्धो मासो अग्नयः पावकाः स्वीतयस्वात्रासो अभुरण्यवो वनर्षदो वायवो न सोमाः हरायो धूमकेतवो वातजूतामुपद्यवी यतम् देवृथगग्नयाः यजा आनो मित्रावरुणा यजा आ देवां कृतं बृहत् अग्नेयक्षिस्वन्दमम् युक्ष्वाहिले बहूत वाव अश्वाग्नेरथीरीव निहोता आपूर्यस्तादः देवीरूपेतरतस्मत्थे अन्यान्या वत्समुपधापयेते हरिरन्यस्यां भवति स्वधावां शुक्र अन्यस्यां ददृशे सुमच्चाः अयमिह प्रथमोदायुधातभृहोता युधिष्ठो अध्वरेष्वीर्याः यमप्ना वा नो मृगावो विरुचुर्वनेषु चित्रं विभ्रं विशेवीशे त्रीणि शतात्रिसहस्रां यज्ञं विघ्नेशश्च देवानवाचा सपर्यन् अवोक्षं हृदैरस्त्रेणं बलिरस्मा आदिभ्रोतारण्यासादयन्ता मूर्धानं दिवो आदतिं पृथिव्या वैश्वानरमृत आजातभग्निम् कविज्ञसम्राजमतिसिञ्चनानामासन्मापात्रम् जनयन्त देवाः अग्निर्मृत्राणि जङ्घनव्यविणस्मिं विपन्ययाः समृद्धः शुक्र आहूतः विश्वे सोम्यं मद्वग्नयुन्द्रेण वायुना पिबा मित्रस्य कामाभिः आयदिषे नृपतिं ते च आनक्षुचिरेतो निषिक्तं दौरधीके अग्निस्तर्धमनवद्यं युवानग्निस्वाद्यं जनयत्सूदयच्च अग्ने सद्धामहते सौभागायतमद्भिन्नां युक्तमानि सन्तु सञ्जास्त्वत्यज्ञे सुजममात्रेणश्वशत्रो यतामपि जुष्ठामः अग्नेऽसि त्वाग्नेहि मन्द्रतामर्कशोकैर्वामहेमहे न श्रोष्यग्ने यं ब्रह्मत्वासवास देवता आवायुं प्रणं तिराधा सारतमाः ते अग्ने स्वाहुतप्रियासस्वन्त सूरयाः यन्ता रोजे भगवा नो जनानामूर्वान्दयम् तगोदाम् ऋतिश्वत्कर्णवर्णे भग्देवैरग्ने सजावाभिः आसीदम् बर्हिषि मित्रोऽयमाप्रातर्या वा नो अध्वरम् विश्वेषामदीतं यज्ञियानां विश्वेषामदीतर्मानुषाणाम् अग्निर्देवानाम वा आवृणानः सुमृळीको भावतु जातवेदाः महो अग्नेस्तविदानस्य सर्वञ्जनागामित्रे वरुणे स्वस्तये ज्येष्ठेऽस्यामसवितुः सवीमनि तद्देवानाम वो अब्जावृणीमहे आपश्चित्युस्तर्यो न गावो नक्षं मृतञ्जरितारश्चयन्द्र या हि वायुर्मनियुतो नो अच्छाप्तग्नहि देवग्रजा सेवि वाजाम् ग्राम उपावतावतं महीयज्ञस्य रक्षुधा उभागं नाहि रञ्जया
यदद्यशूरबुधितेन आगामित्रो अर्यमा सुवापि सविता भगाः आसुते सञ्चतस्त्रिलग्नरोदस्योरभिश्रियम् असादाधीतवृषभम् तम् प्रत्नखायम् वेनश्चोदयत् आतिष्ठम् तम् परिविश्वे अभूषम् श्रियोपसालश्चरति स्वरोचिः महत्तद्विष्णो असूरस्य नामा विश्वरूपो अमृतालितस्थौ प्रवो महे मन्दमानायाम् वसोच्चा विश्वानाराय विश्वाभुवे इन्द्रस्य यस्य सुमाषग्ने स होमहिष्यवो बृह्णम् च रोदसीशपर्यताः बृहन्निधिध्मये शाम्भूरीसत्तम् पृथुस्वरूः येषामिन्द्रो युवासखा इन्द्रे हि मत्सन्दासो विश्वे विश्वमपर्वाभिः महाभिष्टिरोजसा इन्द्रो वृत्रमावृणाच्छब्दानीति प्रमायिना ममिना वत्पानीभिः अहम् यज्ञसमुषधग्मनेष्वाविद्धेना अकृणोद्राम्यानाम् कुतस्तमिन्द्रमाहीनः सन्नेको यासि सत्पते किङ्ता युत्था सम्पृच्छसे समराणस्तु भानेयम् गोचेस्तन्नो हरिवो यत्ते अस्मे महाम्योजवोचसा कदाचनस्तरीरासि कदाचन प्रयुच्छसि आतत्तायुम् रायवक्वनम् ताभिय भूवलर्वम् गोमम् तन्त्यवृक्साले तकत्संये पूर्वपुत्राम् महीयज्ञे सहस्राधाराम् बृहतीम् दुदक्षम् इमाम् तेऽधिजम् प्रभारे महो महीमस्य स्तोत्रेऽधिषनायत्ता आनये तमुत्सवे च प्रसवे च सा सहिमिन्द्रम् देवासस्तवासामधन्नम् विभ्राद्बृहद्देवतु सोम्यम् मद्वा यद्वदद्यज्ञवाता अविःकृतम् वाताजूतो यो आभिरक्षातित्मना प्रजा पूवोषमृदा विराजति उदुत्तम् जातवेदसम् देवम् वहन्ति केतवाः विषे विश्वायशूर्यम् येनापावकचक्षासाभुरन्यम् भञ्जनाम् अनु तुम्बानपश्यसि देयम् या अध्वर्यो आगातज्ञानथेन सूर्यत्वच मध्वा यज्ञसमम् जाते तम् रत्नथायम् वेदश्चोदयच्चित्रम् देवानाम् आनयलाभिर्विदथेषु स्वस्ति विश्वानारस्वरिता देवयेतु अपि यथा आयुवा नो मत्सता नो विश्वञ्जगदमि विद्वे मानीषा यदद्यगच्चा मित्रगम् मृदगा अभिशोहम्या सर्वम् तदिन्द्रदेवसे तरणर्विश्वदर्शतो ज्योतिष्कृदासि सूर्या इष्टमाभासि रोचनम् तत्सूर्यस्य देवत्वम् तन्माहित्वम् मध्यारक्तोद्विजाग्रेसञ्जाभारा यदेदयुक्तहरितः सदस्तादाद्रात्रीवासत्तनुपेशिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपम् गृणुतेऽप्योरुपस्थे अनन्तमण्डद्विषादस्य वाचः कृष्णमण्डद्धरितस्तम्भारन्ति वन्महा आशिशोर्यबलादित्यमहा आसि महस्ते सोमा इमापानस्य देऽर्धादे एव महा आसि वत्सोऽर्यस्मासा महा आसि सप्रादे एव महा आसि मह्ना देवानामसूर्यः पुरोहितो विभुज्यो जलदाभ्यम् सायन्तैव सौर्यम् विश्वे लिम्बस्य भक्षता पशूनि जाते च न मानवो च सा प्रतिभागम् नदीभिमा
अद्यादे वागुदीतासूर्यस्य निरग्रह सप्तिवृता निरवद्यात् तन्नो मित्रो वरो नामामहन्तामदे दुःसिन्धुपृथिवी उतद्यौः आकृष्णेन रजसामत्रमानो निवेशयम् अमृतम् मत्यम् च हिरण्ययेन सवितारथेन देवो या आदिभुवनानि पश्यन्